श्री शनि अष्टोत्तरशतनामस्तोत्रम्। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभो नीलश्छायाहृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशिमरुतकुबेरश्च ईशानसूर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मकस्तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहुरात्मा कर्ता दीनपतिः प्रभुः शमीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। इति श्री भविष्यपुराणे श्री शनैश्चर अष्टोत्तरशतनामस्तोत्रम्।